नमस्ते प्रिय प्रेक्षकाः। अत्र मेल्पतूर् नारायणभट्टवादेन विरचितात् श्रीमन्नारायणीयात् सर्गभेदः इति दशकात् समुद्धृतः अन्तिमश्लोकः 10तमः श्लोकः अहमत्र पठामि। जानन्नुपायमथ देहमदो विभज्य त्रिपुंसभावमभजत् मनुदत्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुद्धिरोगान्। अथ श्लोकस्य पदच्छेदः। जानन् उपायम् अथ देहम् अजः विभज्य त्रिपुंसभावम् अभजत् मनुदत्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयन् त्वं गोविन्द मारुतपुरेश निरुद्धि रोगान्। अथ श्लोकस्य अन्वयः। अथ अजः उपायं जानन् देहं विभज्य मनुदत्वधूभ्यां स्त्रीपुंसभावम् अभजत्। हे मारुतपुरेश गोविन्द, ताभ्यां च मानुषकुलानि विवर्धयन् त्वं मे रोगान् निरुद्धि। अनन्तरं श्लोकस्य सारांशश्च। भो विश्वनाथ, भवतः कारुण्यहेतोः सञ्जात उपायात् स्वयं ब्रह्म स्वदेहं स्वयंभुवमनोः पत्न्याः शतरूपायाः च रूपे स्त्रीपुरुषभावे विभज्य मनुष्यवंशसङ्ख्या वर्धापयितुम् आरभत। तादृशः भवान् मम आमयादीनपि निवारयतु। धन्यवादः।